समाभासम् रविपुत्रयमाग्रजम् छायामार्तण्डसम्भूतम् तं नमामि शनैश्चरम् सूर्यपुत्रो दीर्घदेही विशालाक्षः शिवप्रियः मन्दचारः प्रसन्नात्मा पीडां हरतु मे शनिः ॐ शमग्निरग्निभिः करच्छन्नः स्तपन्तु सूर्य संवातो वा त्वरपा अपसृद्धाः ॐ शं शनैश्चराय नमः ॐ शं शनैश्चराय नमः ॐ शं शनैश्चराय नमः नमस्ते कोणसंस्था च पिङ्गलाय नमोऽस्तुते नमस्ते बभ्रुरूपाय कृष्णाय च नमोऽस्तुते नमस्ते रौद्रदेहाय नमस्ते चान्तकाय च नमस्ते यमसंज्ञाय नमस्ते सौरये विभो नमस्ते मन्दसज्ञाय शनैश्वर नमोऽस्तुते प्रसाद कुरु देवेश दीनस्य प्रणतस्य च कोशस्थः पिङ्गलो बभ्रुकृष्णो रौदोऽन्तको यमः सौरिः शनैश्चरो मन्दः पिप्लदेन संस्तुतः एतानि दशनामानि प्रातरुत्थाय पठेत् शनैश्चरकृता पीडा न कदाचित् भविष्यति ॐ शान्तिः शान्तिः शान्तिः